श्रीमद्वाल्मीकिरामायणं युद्धकाण्डं षट्पञ्चाशः सर्गः हनुमत्कृतो अकम्पनस्य वद तद्दृष्ट्वा कर्म कृतं वानरसत्तमैः क्रोधमाहारयामास युधितीव्रमकम्पनः क्रोधमुचितरूपस्तु धुन्वन परम कामुक दृष्ट् तो सारतिम शत्रुण सारथि वाक्यम ब्रवीत त्रवि रथम प्रापय सारथे एते च बलिनो घ्नि सुबहून राक्षणे एते च बलवंत वा भीमकोपाशवानरा द्रुमशैल प्रहरना प्रमुखे ममता सम्लाघिनो्यहमेत प्रमति सर्व रक्षसाम दृश्यते बलम तत प्रचलता शेन रिना न स्थातुं वा न राशो शेकुः किं पुनर्योधु माहवे अकम्पनशरैर्भग्ना सर्व एवाभि दुर्दुर् दुर्द्रुवुः नान् मृत्युवशमापन्नानकम्पन शरानुगान् समीक्ष्य हनुमान् ज्ञातीनुपस्त उपतस्थे महाबल तम महा प्लव गृष्वा सर्वे ते प्लव समरे वीरा संहिता पर्यवयन व्यवस्थित हनुमत ते दृष्ट प्लव बभूवुर्बलवन्तो हि बलवन्तमुपाश्रिताः अकम्पनस्तु शैलाभं हनुमन्तम् अवस्थितं महेन्द्रैव दाराभिः शरैरभिव

तस्यात् नर्दमानस्य दीप्यमानस्य तेजसा बभूवरूपं दुर्धर्षं दीप्तस्येव विभावसोः आत्मानं त्वप्रहरणं ज्ञात्वा क्रोधसमन्वितः शैलपुत्पाटयामास शैलमुत्पाटयामास वेगेन हरिपुङ्गवः गृहीत्वा सुमहाशैलं पाणिनैकेन मारुतिः महानादं भ्रामयामास वीर्यवान् ततस्तमभिद्राव राक्षसेन्द्रमकम्पनं पुराहि तं चिं शङ्ख्ये वज्रेणेव पुरन्दरः अकम्पनस्तु तद्दृष्ट्वा गिरिशृङ्गं समुद्यतम् देव दूरादेव महाबाण रानैर अर्धचंद्रैर अर्ध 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 तं, पर <coughs> तम पर्वताग्र माकाशे रक्षो बान विदारितम विकीर्णम पतितम दृष्ट्वा हनुमान क्रोध मूर्छितः सोश्वकर्ण समासाद्य रोष दर्पान वितो हरिहि दूर्ण मुत्पाटया मास महागिरि मिवोच्छित मिवोच्छितम तम गृहीत्वा महास्कन्धम सोश्वकर्णम महाद्युतिहि अगृह्य परया प्रीत्या ब्रामं ब्रामया मासभूतले प्रदावन्तुं रुवेगेन बबंजतरसाद्रुमान हनुमान परमक्रुद्ध शरणैदारयन् मही गजस्य सरज सरथान रति रतिनस्थता जगान हनुमान बीमान राक्षसंपदादि पदातिकान पदातिगान् तमन्तकमिव क्रुद्धं तद्रुमं प्राणहारिणम् हनुमन्तपभिप्रेष्य राक्षसा विप्रदुद्रुवुः तमापतन्तं संक्रुद्धं राक्षसानां भयावहं ददर्श वीर शुक्षो चुक्षोभच ननादच

विरराजमहावीर्यो महाकायो महाबलः पुष्पिता शोकसङ्काशो विधूमैव पावकः ततोऽन्यं वृक्षमुत्पाट्य कृत्वा वेगमनुत्तमं शिरस्याभिजघानाशु राक्षसेन्द्रमकम्पनम् सवृक्षेण हतस्तेन सक्रोधेन महात्मना राक्षसो वानरेन्द्रेण पपात च ममार च तम दृष्ट्वा निहतम भूमौ राक्षसेंद्रम कम्पनम् व्यतिता राक्षस सर्वे क्षितिकंपयवद्रुमाह त्यक्त पर यक्त प्रहरणा सर्वे राक्षसास्ते पराजिता लंकाम अभियत् अभियत् युत्रा युत्रासाद दानरेइस्थैर् रबिद्रुताः मुक्तकेश संभ्रता भगनमान पराजिता भयाश्रम चल रंग विदुद्रुवुः अन्योन्यं ते प्रमस्य प्रमत्यन्तो प्रमथन्तो विविशुर्नगरं भयात् पृष्ठतस्ते तु सम्मूढा प्रेक्षमाणामुहुर्मुहुः तेषु लङ्कां प्रविष्टेषु राक्षसेषु महाबलाः समेत्य हरयः सर्वे हनुमन्तम्पूजयन् सोऽपि प्रवृद्ध तान सर्वान हरीन संप्रत्य पूजयत हनुमान सप्त संपन्नो यतार्हम अनुकूलतः विनेदुश्च यथा प्राणम् हरयोजित काशिनः चक्रुच्छस्य पुनस्तत्र सप्राणा नेव राक्षसान् सवीरशोभामबजं जन्महा कपिः समेत्य रक्षाम्सि निहत्य मारुतिः महासुरं भीमम मम मित्रनाशनं विष्णुर्यतेव वोर्व बलं अपूजयन् देवगणांस्तदा कपिं स्वयं स्वयं च रामोति बलश्च लक्ष्मणः तथैव सुग्रीवमुखा प्लवङ्गमा विभीषणश्चैव महाबलस्तदा इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे षट्पञ्चाशः सर्गः